श्रीपरमात्मने नमः अथ प्रथमोऽध्यायः धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः मामकाः पाण्डवाश्चैव किमकुर्वत सञ्जय सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकम् व्यूढम् दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजावचनमब्रवीत् पश्ययिताम् पाण्डुपुत्राणाम् आचार्यमहतीम् चमु व्यूढाम् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुनसमायुहि युयुधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेतिता नः काशिराजश्च वीर्यवान् कुन्तिभोजश्च शैल्यश्च नरपुङ्गवः युधामन्युश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः स्माकम् तु विशिष्टा ये तान्निबोधविजोत्तम नायका मम सैन्यस्य सञ्ज्ञार्थम् ताम् प्रवीमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिन्ययः विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवशूरामदेभ्यः प्रजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तम् तदस्माकम् बलम् भीष्माभिरक्षितम् पर्याप्तम् किलमेतेषाम् बलम् भीमाभिरक्षितम् अयनेषु च सर्वेषु यथाभागमवस्थिताः भीष्ममेवाभिलक्षन्तु भवन्तः सर्व एव हि तथस्य सञ्जनयन् हर्षम् गुरुवृद्धः पितामहः सिंहनादम् विनद्योच्चैः शङ्खम् दद्मौ प्रतापवान् ततः शङ्खाश्च भेर्यश्च प्रणवानत गोमुखाः सहसैवाभ्यन्यन्तसशब्दस्तु मुलोऽभवत् ततश्वेतैर्हयैर्युक्ते महति स्यन्तने स्थितौ माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रधद्मतुः पाञ्चजन्यम् ऋषीकेशो देवदत्तम् धनञ्जयः पौण्ड्रम् दद्मौ महाशङ्खम् भीमकर्मावृपोदरः हनन्तविजयम् राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः कुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सात्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वश पृथिवीपदे सौभद्रश्च महाबाहु शङ्खान्तधुः पृथक् पृथक् सघोषो धारतराष्ट्राणाम् हृदया निरारयत् नभश्च पृथिवीम् चैव तुमुलोक्यनुनादयन् यनुनादयन् अर्हव्यवस्थितान् दृष्ट्वा भारतराष्ट्रान् प्रतिध्वजः प्रवृत्ते शस्त्रसम्पादे धनुरुद्यम्य ऋषी तदा वाक्यम् इदमाहमहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथम् स्थापयमेच्युत यावदेतान्निरीक्ष्येऽहम् योद्धृकामानवस्थिता कैरमया सहयोद्धव्यम अस्मिन् रणसमुद्यमे युोतस्यमानान् पिक्षेहं यकेतेत्र समागताः भारतराष्ट्रस्य दुर्बुद्धे युद्ध्ये प्रियचिकीर्षवः संजय उवाच एवमुक्तो ऋषीदेशो गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषाम् च महीक्षिताम् उवाच पार्थपश्यैतान् समवेतान् कुरूनिति तत्रापश्य स्थितान् पार्थ पितॄनत आचार्यान् आचार्यान्मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखीं सदा श्वशुरान् सुहृदश्चैव सेनयोरुभयोरपि न् समीक्ष्य सकौन्ते यत् सर्वान् बन्धूनवस्थितान् कृपया परया विष्टो विशीदन्निदमब्रवीत् अर्जुन उवाच दृष्ट्वेवम् स्वजनम् कृष्ण युयुत्सुम् समुपस्थितम् ीदन्ति मम गात्राणि मुखम् च परिशुष्यति वे पथुश्च शरीरे मे रोमहर्षश्च जायते भ्राण्डीवंस्रंसते संसते परिदैहते न च शक्नोम् व्यवस्थातुम् भ्रमगीवश मे मनः निमित्तानि च पश्यामि विरलीतानि केशव न च श्रेयोनुकश्यामि हत्वा स्वजनमाहवे न काङ्क्षे विजयम् कृष्ण न च राज्यम् सुखानि च किम् नो गोविन्द किम् भोगैर्जीवितेन वा येषामर्थे काङ्क्षितम् नो राज्यम् भोगा सुखानि च तैमेव स्थिता युद्धे प्राणान्स्त्यक्त्वा धनानि च आचार्याः पितरः कुत्रास्तथैव च पिता महा। मातुलाः श्वशुराः कौत्राः श्यालाः सम्बन्धिनस्तथा हन्तुमिच्छामि भ्रतोऽपि मधुसूदन अपि त्रैलोक्यराज्यस्य हेतो किम् नु महीकृते निहत्यधार्तराष्ट्रान्नः का प्रीतिस्याचनार्दन पमेवाश्रयेतस्मान्हत्वैतानाततायिनः तस्मान्नार्हा वयम् हन्तुम् भारतराष्ट्रान् स्वबान्धवान् स्वजनम् हि कथम् हत्वा सुखिनस्य ममाधव यद्यप्येतेन पश्यन्ती लोभोपहतचेतसः कुलक्षयकृतम् दोषम् च पातकम् कथम् न ज्ञेयमस्माभिः पापादस्मान्निवर्तितुम् कुरुलक्षयकृतम् दोषम् प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनाः धर्मे नष्टे कुलम् कृत्स्नम् अधर्मा अधर्माभिभवात्कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्टा जायते वर्णसङ्करः सङ्करो नरकायैव कुलध्नानाम् कुलस्य च पतन्ति पितरो येषाम् लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलध्नानाम् वर्णसङ्करकारकैः उत्साद्यन्ते जातिधर्माः कुलधर्माश्च शाश्वताः उत्सन्नकुलधर्माणाम् मनुष्याणाम् नरके यतम् वासो भवतीत्यनुशुश्रुम अहोपथमहत्पापम् कर्तुम् व्यवसिता वयम् यद्राज्यसुखलोभेन हन्तुम् स्वजनमुद्यताः यदि मामप्रणीकारम् अशस्त्रम् शस्त्रपाणयः धार्तराष्ट्रणेऽहन्युस्तन्मेक्षेमतरम् भवेत् सञ्जय उवाच एवमुक्त्वा शुनः सङ्ख्ये रथोपस्थ उपाविशत् सृज्य सशरम् चापम् शोकसंविघ्नमानसः हरि ओम् दर्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायाम् योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः श्रीकृष्णार्पणमस्तु हरे नमः हरे नमः